योगशान्तिप्रदं गणाधीशस्तोत्रम्। कर्दम उवाच कयोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्दस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेष तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाक्ष तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हन्ते गच्छति महामते तदते गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीश इष्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिं। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। कर्दम उवाच कयोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्दस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेष तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाक्ष तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हन्ते गच्छति महामते तदते गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीश इष्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिं। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। कर्दम उवाच कयोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्दस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेष तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाक्ष तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हन्ते गच्छति महामते तदते गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः।
चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश इश्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिं तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। कर्दम उवाच कयोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्दस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेष तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाक्ष तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हन्ते गच्छति महामते तदते गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश इश्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिं तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। कर्दम उवाच कयोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्दस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेष तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाक्ष तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हन्ते गच्छति महामते तदते गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश इश्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिं तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। कर्दम उवाच कयोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्दस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेष तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं
गणः समूहरूपाक्ष तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हन्ते गच्छति महामते तदते गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश इश्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिं तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। कर्दम उवाच कयोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्दस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेष तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाक्ष तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हन्ते गच्छति महामते तदते गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश इश्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिं तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। कर्दम उवाच कयोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्दस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेष तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाक्ष तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हन्ते गच्छति महामते तदते गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश इश्चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिं तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। कर्दम उवाच कयोपायेन भुवस्य
योगशान्तिः प्रलभ्यते। तदर्थं पूजनीयं किं तद्दस्यो जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तिरोगप्रदं मतं। योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने। य आदिः प्रलयान्तेष तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं। गणः समूहरूपाक्ष तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने। नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हन्ते गच्छति महामते। तदते गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं। तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा। मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीश इश्चित्ते नित्यं प्रतिष्ठितः। चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज्य तदैश्चर्यं तथैव च। योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिं। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने। तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। कर्दम उवाच कयोपायेन भुवस्य योगशान्तिः प्रलभ्यते। तदर्थं पूजनीयं किं तद्दस्यो जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तिरोगप्रदं मतं। योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने। य आदिः प्रलयान्तेष तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं। गणः समूहरूपाक्ष तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने। नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हन्ते गच्छति महामते। तदते गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं। तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा। मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीश इश्चित्ते नित्यं प्रतिष्ठितः। चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज्य तदैश्चर्यं तथैव च। योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिं। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने। तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। कर्दम उवाच कयोपायेन भुवस्य योगशान्तिः प्रलभ्यते। तदर्थं पूजनीयं किं तद्दस्यो जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तिरोगप्रदं मतं। योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने। य आदिः प्रलयान्तेष तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं। गणः समूहरूपाक्ष तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने। नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हन्ते गच्छति महामते। तदते गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं। तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा। मोहरूपा महासिद्धिर्बुद्धिश्च
बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश इष्टित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदैश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिं तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति श्री मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रम् श्रीगणेशार्पणमस्तु। ॐ गङ्गणपते नमः।